यथा लब्धोपचारे पञ्चोपचारार्थं पुष्पाणि समर्पयामि। श्री सर्वायुर्भ्यो नमः। यथा लब्धोपचारे पञ्चोपचारार्थं पुष्पाणि समर्पयामि। नमस्करोमि। श्री सर्वायुर्भ्यो नमः। ठाकुर जी के पंचामृत में डाले थे, चम्मच मंगवा लीजिए। हरि ओम। सहस्रशृगावुरुहः सहस्राक्ष सहस्रवातसा भूमिगुम् अस्मिर्वाततिष्ठदशाङ्गुलम्। लाइव चालू थी। बोले चाहिए ना। क्या हो गया? ठाकुर जी को उठा कर, चम्मच दे। हाँ, चम्मच, चम्मच के साथ ही डालना। बोलो। हाय। कैसे हो? कैसे हो सब? डाल के रख के छोड़ दीजिए। जब मैं बोलती हूँ तभी चुप हो जाता है। अच्छे से उधर। से रख देती हूँ। हाँ, लगा लो। क्या हुआ, थक गए? बताइए, अभी कथा भी स्टार्ट नहीं की। शादी में 6 घंटा बैठना। आपके शादी तो बोलते हैं जयमाला में ही, जयमाले भर शादी के टाइम नहीं में। नहीं, पंडित जी को स्पेशल दक्षिणा को ऑफर दे दी पंडित ज्यादा है। हाँ, पहले के शादी में बैठल बैठल पैर एकदम हम लोग की। अभी तो जितना शादी इतना देरी में होता है, उससे बेसी टाइम में तो जयमाला। हाँ। कैमरा वाले भाई लोग कहेंगे, पंडित जी जल्दी खत्म करा, जल्दी खत्म करा। और जब कोई स्टेज पे फोटो खींचेगा ना, वो तो हुआ ना। हाँ, वो ना। अरे, थोड़ा ऐसे हो जाइए, थोड़ा वैसे हो जाइए, थोड़ा इधर से घूम जाइए। ये पूरे स्टेज के मथ के रख देते हैं। हाँ, उतना अगर क्या करे, पब्लिक फिर भी बोलता है कि फोटो नहीं अच्छा है ना। वो भी दो बातें सुननी पड़ती। सही है। ऐसे गाना है ना। हरे ओम। अहं रावणस्य भगवांसितबाहुराजन्यहृतरोधसदृश्य रावणशुद्रो जयायत, चन्द्रमावणसो जातः, चक्षौ सूर्यो जयायत, स्रोतद्वायुक्षप्राणस्य मुखादग्निर्जायत। एक दिया जला है। हे अमृता, बेलना कहाँ है? हाँ, उहे बेलना। एक एक को चाहिए, एक को रही ना। जब हम लोग आके दो रखे हैं, उन लोग कहाँ? अर्जुन, मेरा फोन दो। हरि ओम। मङ्गले ज्योति ज्योतिर्ने स्वाहा, स्वयो ज्योति ज्योति सूर्यः स्वाहा, यज्ञे वृष ज्योति वृषः स्वाहा, ज्योति सूर्य सूर्यो ज्योतिः, चन्द्रमां जातः, चक्षु आगे ना पूजा वाला। प्रत्यक्षदेवं दृश्यामि यत् नमो नारायणाय मध्याजानं। ऋषिकेशाय नमः, गोविंदाय जो आप लोग को नमः। पहचान रहा हो, कमेंट में बता देना। हाथ पकड़िए। कौन को पहचान? हरि ओम। ओम नमो सहस्राय सहस्रमूर्ते। जब खा लो, 1 घंटा पहले फोन करके अगर ना खिलाऊं तो बताना। सहस्रनाम पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः। कल घूम रही थी तो नीता भी यही बोली, कचौड़ी बना के अकेले खा ले रही हो, हम लोगों ने। मैं आपको सारा वीडियो देखती, लाइक करती हूँ। मैं बोली, आइए, जिस दिन खाना उस दिन आइए। यदभूतं यच भाव्यं मा उदाभृततशेषाणो यदन्नेनातिरोहति। नमो नारायणाय नमः। श्री विष्णवे नमः, श्री विष्णवे नमः, श्री विष्णवे नमः। ससंध्वजगरं सगरेटकुण्डलं समेतवस्त्रं शिरसानुभक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णु शिरसा चतुर्भुजं भुवस्व। नमो नारायणाय नमः। ये तो बोलते। श्री विष्णवे नमः। गया। लग जाएगा ना उसमें। गिर गया। दाहिना से जल डालो। वो फूल गिर गया। दाहिना से जल डालो। हाँ, ठाकुर जी को ठाकुर जी को भी डालना है। हरे ओम। ओं शुद्धमाल सर्वशुद्धमाल मणिमालस्तस्मिनः श्वेतासदाक्षरुद्राय पशुपतये गृणान्यम अवतारुद्राणभुरूपा आर्जन्याः सर्वेः। सुरेंद्र को चाची। सुमन के फोन वो अच्छी हुए कहले रहली ये है। सुमन आंटी हुए ना ये। अच्छा। हुए लोकेशन। हरि ओं। कस्तूरे तिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमोतिकं करतले वेणुतले कङ्करं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली कोष्ठे परिवेष्टिते विजयते भूपालचूडामणिं श्रीचन्द्रानुलेपनं श्रीशालिग्रामदेवताभ्यो नमः। त्वां सर्वाखण्डस्वामोघदे समो राजाः ब्रुवालक्ष्माधर्चतः श्रीखण्डचन्दनं दिव्यं गण्डायोष्मनोहरं विरेपणं सुरश्रेष्ठं चन्दनं प्रतिजेहतां। हरिः ओं। ॐ सुजात ज्योतिघास सर्वमारुतमाधववासुयज्ञं स्वरूपकं सम्भवसो विभावसो। हरिः ओं। यज्ञोपवीतं परमं पवित्रं प्रजापतिर्य सहज पुरस्तात् आयुष्मग्रहविमोक्षसुभ्रं यज्ञोपवीतं परमस्तु तेजः। यौदान्तिरक्तसुक्तं समर्पयामि, वस्त्रानुदान्त्याचमनं समर्पयामि, च जलं समर्पयामि। लोग जुड़े हैं। जलं समर्पयामि। श्री शिवाय देवताभ्यो नमः। हरिः ओं। अक्षरप्रविदन्तः अधुनस्तो सम्भावनान् सुशोभिता मया हिता भक्ताय ग्रहणा परमेश्वर उपदेवतिमोदसुन्दरपदेव सजितद्वारिदेव मालिकानि सुगन्धानि वल्याधारे प्रभो पूजानि पुष्पाणि प्रतिगृहीतां पुष्प। मैं पूजा में हूँ भैया, कथा हो रहा है। हरिः ओम। से शालिग्राम देवताभ्यो नमः। श्री सत्यनारायण देवताभ्यो नमः। सत्यनारायण भगवान का कथा हो रहा है। नमो नारायणाय नमः। श्री विष्णवे नमः। श्री विष्णवे नमः। श्री विष्णवे नमः। हरिः ओम। ओके। त्वां गन्धर्वागण स्वामी स्वा दो बनाना है आई बाप और दो। मम्मी, मम्मी, अरे सुबह जो लाए थे, किधर है? दो दो दो। दो वहीं पे रखे थे चेयर पे। दो और पान करता। हाँ, सब दोनों लाए। हरि ओम। अहं हे देव भोगे प्रायेति बाहुजाय जं हे देव समानं हस्ताधनो वायुनानपुमानपुमानपुमागो संपरिपाक विश्वदा सिन्दुरं शोभनं रक्तं सौभाग्य सुवर्धनं सुभदं कामधं चैव सिन्दूरं प्रतिगृह्यतां च गुलालं च चन्दनमेव च वीरो नाचितं देव यथास्थान देव नमो नारायणाय नमः। श्री विष्णवे नमः। श्री विष्णवे नमः। श्री विष्णवे नमः। एक गोली रखने के लिए। तुम लोग ही रखेंगे, उधर ही रखना। इसका काम हो गया, तुलसी जी का काम हो गया और ये एक ये उसको भी रख दो। हल्दी में काम आएगा। हाँ, हल्दी में काम आएगा। पान पत्ता ही में डाल दो। हरि ओम। नानाविवाल्य समर्पयामि धूपम् आघ्रापयामि। क्या होगा? ओम ब्राह्मणस्य मुखस्य शत्रुजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत श्रोतद्वाय प्राणक्षमुखादग्नेर्जायत दीपं घ्राणं देवेशी त्रिलोके ब्राह्मण भक्तदीपं प्रेक्षामि देवाय नमः। राहि मन्दिरायाद ऊर्जाद दीपं ज्योतिर्नमस्ते। श्यामा तुलसी। ज्योति स्वाहा ज्योति ज्योति श्रिय स्वाहा ज्योति स्वाहा ज्योति श्रिय श्रियो ज्योति स्वाहा। प्रदक्ष दीपं दर्शयामि। ओम श्री शालिग्राम देवताभ्यो नमः। श्री सत्यनारायण देवताभ्यो नमः। श्री सर्वाय देवताभ्यो नमः। प्रदक्ष दीपं दर्शयामि। हस्तो प्रक्षाल्य ऋषिकेशाय नमः, गोविन्दाय नमः। आपको जल्दी कर जहाँ पूछना। ऋषिकेशाय नमः, गोविन्दाय नमः। हरि ओम। मौनवयासितन्तरिक्षगं शिशुनोद्योगो समवर्ततः कुलं भूमिदृशः श्रोत्रादृथा लोकां गगनमयं शगराखाडखडानि च दधीशिरदानि च भैर्भोजनं चैव नैवेद्यप्रतिगृह्यताम्। त्वदेवमस्तु गोविन्दं तुभ्यमेव स्वप्रदेशं कृत्वा प्रसिद्ध परमेश्वर। त्वदेवमस्तु गोविन्दं तुभ्यमेव स्वप्रदेशं कृत्वा प्रसिद्ध परमेश्वर। शिष्णोभ्यो भूषणवाणदाभ्यां भौमेश श्रोत्रा तथा लोकान् अकल्पयन् शिखराघाटघटानि च देशीलघटानि च भोजनं चैव नैवेद्यं क्रियतां प्राणाय स्वाहा प्राणाय स्वाहा उदानाय स्वाहा स्वनाय स्वाहा व्यानाय स्वाहा वरदाय विधानमसे स्वाहा नैवेद्यास्पदं जलं समर्पयामि, उच्छाजलं समर्पयामि, शुद्धाजलं समर्पयामि। फल को स्पर्श कर लेना ऊपर। ओम फल तो चढ़ा हुआ है ना, स्पर्श कर लेना। ओम जफलाद्रे फलाय पुष्पयाक्ष पुष्पेन विरपदे प्रसोस्तानो उच्छन्तव गौंगज अखण्डित फलं समर्पयामि, फलान्त्यास्मिन् जलं समर्पयामि। हरे ओम यत्प्रियेण हरिहा देवाय देवाय कृतवतः नस्तोऽस्यासि ग्रीष्म इदं सर्वदवे। कल को बजे ले जाओ। पुण्यफलं महादिव्यं नागबले तीर्थमेलादिचूर्णं सायुक्तं ताम्बूलं प्रतिगृह्यतां सुधार्थे लादनष्टं ताम्बूलं समर्पयामि। श्री गौर्यादि प्रत्यादिभ्यो नमः। नहीं, रूम तो ले बनी, रूम तो ले बनी ऊपर 2 BHK, ऊपर 2 BHK room ले बने। हाँ? कहाँ कहाँ रूम ले होटल में? मुख सुधार्थे लादनं सिद्धं ताम्बूलं समर्पयामि। यथाशक्ति रूपेण धनदक्षिणां समर्पयामि। कुल दक्षिणा चढ़ा दो। हिरण्यगर्भः समवर्तदाग्रे भूतस्य जातः पद्रेण यासिकसादाधारविद्यामोस्तदेवाङ्गस्मै देवाय हविर्देवः। हिरण्यगर्भः समवर्तदाग्रे भूतस्य जातः पद्रेण यासिक सादाधारविद्यामोस्तदेवाङ्गस्मै देवाय हविर्देव। ॐ भूर्भुवस्वः श्रीश्रवाय देवताभ्यो नमः। यथाशक्तिरूपेण दक्षिणां समर्पयामि। हस्तवक्षपुष्पं क्रियातः श्रीगौर्यादिगमुत्यादिदेवताः प्रार्थयेत। हरिः ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय सुतय विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। भक्तार्तिनाशन पराय गणेश्वराय सर्वेश्वराय सुभदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्तः प्रसन्न वरदाय नमो नमस्ते। नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमः। नमस्ते रुद्ररूपाय करिरूपाय ते नमः। विश्वरूप स्वरूपाय नमस्ते ब्रह्मचारिणे भक्तः प्रियाय देवाय नमस्तुभ्यां विनायक लम्बोदरं नमस्तुभ्यां सततं मोदकं प्रियं निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा त्वं वैष्णवी सत्किरणं विश्वासबीजं परमाशिवाय सम्मोहितं देवि समस्तमेतत् त्वं मे प्रसन्नां भुवि मुक्तिहेतुं भूर्भुवस्वः प्रार्थना नमस्कारं समर्पयामि। नमस्करोमि। दीदी आपके श्री गौर्यादिभ्यो नमः। श्री तुलसी वरुणाधिदेवताः प्रार्थयेत। हरिः ओम्। हरिः ओम्। हेलो। देवदाने सर्वादेवतमानो महादतो उत्पन्नो सिद्धागुणोदितो विष्णुस्यं तत्त्वो सर्वदृढानि देवे सर्वे त्वयि स्थिता प्रतिष्ठन्ति भूतानि त्वयि प्राणप्रतिष्ठिता शिव श्वेतवासी विष्णु च प्रजापति आत्मा रुद्र विश्वदेवस्तुतिगा त्वयि तिष्ठन्ति सर्वे कामफलप्रदासारादेव पूजा भोजनं सन्तौ गुरुमे देव प्रसन्नो भव सर्वदा। नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमङ्गलाय सुभासहस्ताय शासनाय जलाधिनाथाय नमो नमस्ते। श्रीकंसे वरुणाधिदेवताभ्यो नमः। हे भयहारिणि हे भयतारिणि शोक विनाशनि पावनि गंगा शंभु जटा में विराज रही शुभदायनि मोक्ष प्रदायनि गंगा भागीरथी जननी जन को सुचि। कष्ट हरो दुःख दूर करो शुभदायिनी मोक्ष प्रदायिनी गंगा। कष्ट हरो दुःख दूर करो शुभदायिनी मोक्ष प्रदायिनी गंगा। श्री गंगा देव्यो नमः। प्रार्थना नमस्कारं समर्पयामि नमस्करोमि। हरि ओम। पंखा चालू कर दो। गर्मी हो रहा है? आपको नहीं गर्मी हो रहा है? लाइट ले है ना? नहीं लाइट। अत्य श्री सूर्यादि नवग्रह मंडल देवता नमः। मम्मी मिट्टी नहीं खेल। बाबू चालू कर दो ना। अच्छा लग रहा है वही आप। हेलो। अच्छा नाही कपडे पूजा कसं होती। Hello hello. लाल रंग के सूर्य और लाल रंग के मंगल, उन दोनों के लिए लाल फूल से प्रार्थना की जाती है। वो वाला भी पीला वाला भी मस्त लगा तो बड़ा वाला वो भी और अच्छा इस लगा बंद हो गया। क्या करना है? वो ठीक है। चाहिए था तो बोल देना चाहिए था ना। अब चढ़ा दे किसी को ना। अबे कौन है रे? प्रार्थना करना है। हरि ओम। ब्रह्मा मुरारी त्रिपुरांतकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्र शनिराहुकेत्व सर्वे ग्रहा शान्तिकरा भवन्तु। सूर्येषु देवतेन्दुरुच्च पदवी सन्मङ्गलं मंगल सद्बोधि च बुधो गुरुश्च गुरुता शुक्रं सुखं संसने राहुर्बाहुबलं करोतु सततं केतुकुलस्योन्नते नित्यं प्रीतिकरा भवन्तु मम ते सर्वे कुलाग्रहा। गणनायक भास्कर चंद्र पूजा बुध भापति भार्गव मंद खगा रवि चंद्र विमर्दन केतयुता प्रभवन्तु सदा भवतां शुभदां। गुरु शुक्र शनेश्वर केतुयुता बुध भौम निशापति शांति करा गुरु सूर्य समर्पित पुष्पलता ग्रहराज नमामि नमामि सदा ग्रहराज नमामि नमामि सदा। सूर्य हरे तम कष्ट करे कम चंद्र बड़े मुद मंगल कारे बुद्धि पवित्र करे बुद्ध नित्य बढ़ावत ज्ञान गुरु सुख कारे सुच जीवन शुक्र सदैव करे सन शोक हरे रवि दृष्टि निहारी राहु रहे गति केतु करे मति दिव्य नवग्रह सोहत वारे राहु रहे गति केतु करे मति दिव्य नवग्रह सोहत भारे। श्री सूर्यादि नवग्रह मंडल देवताभ्यो नमः। प्रार्थना नमस्कारं समर्पयामि नमस्करोमि। श्री भगवते सदाशां शुभ शुभ श्रीवाराय नमः। चैतन्य सुमनं मनं मनमनं मानं मनं मामनं विश्वासार सरं सरं सर सरं सारं सरं वासरं माया जाल धवं धवं धव धवं धावं धवं माधवं कैलासाधिपति भवं भव भवं भावं भवं शङ्करं भावं भवं शङ्करं। श्री भगवती भोलेनाथ देवताभ्यो नमः। प्रार्थना नमस्कारं समर्पयामि नमस्करोमि। अत्यः ब्राह्मणवर्णः। हाथ में जल लेना, दाहिना हाथ में। कहाँ कहाँ से लोग आ जाते थोड़ा सा पैर पोछ लेना है, दोनों हाथ लगा कर पैर पोछ लेना है। नमो ब्रह्मण्य देवाय गो ब्राह्मणाहिताय च जगद्धिताय कृष्णाय गोविंदाय नमो नमः। हाथ मिला। हस्तो प्रक्षाल्य हृषीकेशाय नमः, गोविंदाय नमः। चन्द्रः वन्दिते नित्यः पवित्रं पापनाशनम् आपदा हरते नित्यं लक्ष्मी तिष्ठतु सर्वदा। कुछ दक्षिणा लेना है तुम्हें यथाशक्ति। हाँ, तथा भक्ति खूब करो, दक्षिणा कम रहेगा चलेगा। सही बात, भाव के दक्षिणा है। ये दक्षिणा क्या है? दक्षिणा आज है, कल नहीं है, लेकिन भक्ति आज रहेगा तो कल भी रहेगा। मम्मी, मेरा फोन लियो क्या? भाव रहेगा तो दक्षिणा। कल्याणमस्तु, आरोग्यमस्तु, मंगल्यमस्तु। हाथ जोड़ना पैसे का ब्राह्मण अच्छा छिलके आशीर्वाद है, हाथ जोड़ के प्रणाम कर देना चाहिए। चला गुरु महाराज जी का ध्यान करेगा। शादी है परसों गोल्डी। गुरु दीक्षा लिए हैं, गुरु मंत्र लिए हैं, नहीं लिए? कन्यादान कौन करेगा? हाँ, चल। बिना गुरुमुख में कन्यादान नहीं करते, कैसे समझ जाओगे? कल हो जाए। हाँ। ಇಲ್ಲ। एक मिनट आए। तीन पंडित गुरु और है विशेष रूप से जो सबके पंडित जी, हम कन्यादान देंगे अपने बेटे का दिक्कत है? आप भी दे दीजिएगा। नहीं, हम दे। आप भी दे दीजिएगा साथ में। साथ में तो इन लोग रहेंगे, आप भी देना। नहीं, एक तो एक दो आदमी कहला कि तू कन्यादान दे दे, तो हम कन्यादान दे। कोई बात नहीं, आप दे दीजिए, हम उसी नहीं बोल रहे हैं। कन्यादान मामा मामी देते हैं बैठ करके, दुनिया देता है कन्यादान, देना है आप भी। इन लोग जैसे गठबंधन में इन लोग देंगे, आप भी इस हाँ, आप भी अपना जो भी होगा, आप भी संकल्प ले लीजिएगा अलग से। हरि ओम। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तद्विदं दर्शितं येन तस्मै श्री गुरुवे नमः। श्री गुरुचरणकमलेभ्यो नमः। अनन्तकोटि नमस्कारं समर्पयामि, नमस्करोमि। श्री सरस्वती देव्यो नमः। हरि ओम। या कुन्देन्दुसारहार धवलाय शुभ्रवस्त्राभृताय वीणावरणमण्डितग्राय श्वेतपद्मासनाय ब्रह्माजितसङ्ग्रहप्रभृते देवै सदा वन्दिता सा पातु सरस्वती च भगवते निःशेषजाड्महा सरस्वती च महाभाग्ये विद्या कमललोचन विद्यां देहि विशालाक्षे विद्यां देहि। नमस्ते श्री सरस्वती देव्यो नमः। श्री गुरुचरणकमलेभ्यो नमः। श्री वेदव्यासाय नमः। अनन्तकोटि नमस्कारं समर्पयामि। तालब्दोपचारे पुष्पाणि समर्पयामि, नमस्करोमि। तो यही करते हैं तो गाड़ी से वो कल कल ही है ना? हाँ, और आगे। कथा स्टार्ट होने वाली। बीजेपी फोटो मतलब नाम है। हरि ओम। परिवार बड़ा। अविघ्नमस्तु, मंगल्यमस्तु, नमो नारायणाय नमः। चलिए, सभी लोग हाथ में से कुछ ले लेंगे। और कोई एक व्यक्ति आ जाएगा, सबको तिलक लगा देंगे। पता नहीं तुम हुआ। काली से पैसा नहीं लगाता। चल बैठो अभी। 10, 10, 10। हाँ, 10 मिनट। यहीं से प्रैक्टिस करो, ससुराल जाने में। कोई बात नहीं, कोई बात नहीं, मैं रिजल्ट। हाँ, सही बात। इनको पैर लग रहा है। नहीं। भाभी को। अरे नहीं, कोई बात नहीं, चलो। कोई बात नहीं। पता पता चलेगा कि उठ के कहीं चली जाए, उससे अच्छे से भाई कैसी। वहाँ कैसे शादी के टाइम में कैसे बोलेंगे कि पैरवा सीधा कर दो? कोई बात नहीं। 3 घंटा में शादी करवाइएगा, 3 घंटा में शादी हो जाएगी। हो जाएगा। वो तो अपने ढल जाएगी। प्रेम से बोलिए वृंदावन बिहारी लाल की जय हो। श्री सत्यनारायण भगवान की जय हो। हरि ओं शुक्लां ब्रह्म विचार सार परमा माद्यां जगत् व्यापनी वीणा पुस्तकधारणीं च भयदां झाडान्धकारापां हस्ते स्फटिकं मालिकं च विदधति पद्मासने स्थितां वन्दे त्वां परमेश्वरी च भगवती बुद्धिप्रदां शारदाम्। अद्य प्रथमोऽध्यायः प्रेमशूली वृंदावन बिहारी लाल के जय हो। क्या उत्तर पड़ रहा है? कथा संस्कृत में सुनेंगे कि हिंदी में? भोजपुरी में हिंदी में कहीं हमने के हिंदी में नहीं सुन संस्कृत में कहें। हाँ। कोई बात नहीं। अस्य प्रथमोऽध्यायः व्यासवाच यज्ञामिसारिण्यः ऋष्यः सोनकादय प्रकृतिक्षेम्णे सर्वे स्वसमतोदानिगं खलु वर्तेना तपसा वा प्राप्ते वाञ्छति फलम् तत्सर्वं श्रोतुमिच्छामः कथस्व महामुने। श्रुत्वा च नारदैव सम्पृष्टो भगवान् कमलापते सूर्यस्य यथेवाह कृतध्वस्माहितः। एकदा नारदे योगी प्राणोग्रहकाङ्क्षया प्रयत्नं विधानं लोकानां मृत्युलोकमागतः तत्र दृष्ट्वा जनानां सर्वाणां क्लेशविधान् नानायोनिष्वत्पन्नः क्लिश्यमान स्वकर्मभिः केनोपायनं चेत् स दुर्नाशो भवेत् ध्रुवम् इति सांसदं स विष्णुलोकः गतास्तदा। तत्र नारायणं देव कृष्णवर्ण चतुर्भुजं शङ्खचक्र गदा पद्म वनमाला विभूषितं दृष्ट्वा तं देवदेवस्तं हस्तदोषमुचक्रमे नारदुवाच नमो माङ्गं मनस्थितं रूपाणनन्तशक्ते आदिमध्यहीनाय निर्गुणाय महात्मने सर्वे समाधिभूताय भक्तानां त्रिनाशिने। श्रुत्वा स्तोत्रतो विष्णुनारदः प्रत्यभाषत। श्री भगवानुवाच। पहला अध्याय में व्यास जी ने कहा कि एक समय नैमिषारण्य तीर्थ में सूत शौनकादि 88,000 ऋषियों ने पुराणवेत्ता सूत जी से पूछा कि हे सूत जी, इस कलयुग में वेद विद्या रहित मनुष्यों को प्रभु भक्ति किस प्रकार मिलेगी तथा उनका उद्धार कैसे होगा? हे मुनि श्रेष्ठ, कोई ऐसा व्रत अथवा तप करिए जिसके करने से मनोवांछित फल की प्राप्ति हो। अच्छा, जो 88,000 ऋषि मुनि साधु संत महात्मा थे, अचानक उनको ऐसा क्या समझ में आया वो कलयुग के विषय में पूछने लगे? इससे पहले भी उन्होंने कलयुग देखा था शायद, लोगों को पता नहीं वो कि देखे होंगे या नहीं देखे होंगे, लेकिन स्वाभाविक है कि कलयुग देखे होंगे। ये जो कलयुग चल रहा है वर्तमान स्थिति में, अभी फिलहाल ये 28वां कलयुग चल रहा है। इसी प्रकार 27 कलयुग बीत चुका है और किसी हर जो सूत शौनकादि संत जो है, जो ऋषि हैं, और हर एक युग में जन्म लेते हैं, हर एक युग में जन्म लेते हैं। कारण कारण उनका पुण्य जो है वो प्रबल है। पुण्य के प्रताप से ही वो हर बार जन्म लेते हैं और ये भगवान श्री सत्यनारायण की कथा में ही पूर्व जन्म की कहानी सुनने के लिए मिली है। लाइक सूत शौनकादि 88,000 ऋषियों ने सोचा कि कलयुग प्रारंभ होने वाली है और कलयुग में लोग वेद विद्या से रहित हो जाएंगे, यानी वेद का ज्ञान लाइव मतलब ऐसे ही लोग देख रहे होंगे। वेद जो है लुप्त होने जो के लोग जुड़ कगार रहे हैं पर यहाँ है। पे ना, वो ऐसे देख रहे होंगे। तो लोगों को कल्याण होगा कैसे? लोग कैसे अपना धर्म को समझें? अभी इससे पहले हम लोग वार्तालाप कर रहे थे सभ्यता और संस्कार की। हो गए आज के 20 साल पहले जो सभ्यता संस्कार थी हमारे अंदर, खुद हम अपने आप को ही बदल दिए। बदलने वाला कोई और दूसरा नहीं है। हम खुद बदले। अपने आप से ही बदल दिए। कारण संयम के घोड़ा का लगाम हम बराबर अपने ऊपर नहीं लगा, इसकी वजह से। इसलिए यथासंभव जितना हो सके, देखिए, किसी भी चीज की एक सीमा जो है ना, लोगों को सुरक्षित रखता है। अब यही अगर हिंदुस्तान पाकिस्तान का जो बंटवारा हुआ, वहाँ पे अगर बॉर्डर बराबर नहीं बनाया जाता, वहाँ पे अगर सैनिक नहीं होते, तो पता चलता रोज मार होता, रोज लाठा लाठी होता ना। ऐसे तो खैर तोप और बम गोला से ही हो रहा है, ऐसे लाठा लाठी हो रहा है, तू इधर आओ हम उधर आ रहे हैं। लेकिन एक दायरा बना दिया गया, एक बॉर्डर बना दिया गया, निर्धारित स्थान दे दी गई, तो लोग अपने अपने दायरे में सीमित रहे। और जब दायरे से बाहर जाएंगे तो ऑपरेशन तो हुआ ही, सिंदूर ऑपरेशन जो हुआ, तो स्वाभाविक है ऐसा ऐसा अपने जीवन में भी होता है। यदि हम अपने अगर जीव को विशेष करके अगर खाने पीने पर अगर उत्साहित कर दें, तो पता चलेगा शुगर के मरीज बन के बैठ गए, कोलेस्ट्रॉल बढ़ गया, यथावत शरीर अस्वस्थ हो गया। तो जो साधु संत महात्मा थे उन्हें ज्ञान था कि कलयुग में ऐसा होने वाला है, तो लोगों का उद्धार कैसे होगा। लोग जो है हर एक बात के पीछे झूठ का सहारा लेना स्टार्ट करते हैं, सत्य गायब हो जाएगा। तो जहां सत्य गायब होता है वहीं से सत्यनारायण के प्राकट्य।